ओम श्री सूर्यदेवाय नमः। श्री सूर्याष्टकम्। श्री गणेशाय नमः। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा हुक्चक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदा ध्यन्तशून्यं च तेषोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा हुक्चक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदा ध्यन्तशून्यं च तेषोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं
स्वयं ज्योतिरूपं च सूर्यं नमामि। सदाहुकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदाहुकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदाहुकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं
स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा होकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्यरूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा होकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि।
चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्य रूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा होकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्य रूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा होकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदाध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्य रूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव
स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा होकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदा ध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्य रूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। जगन्नाथमेकं जगत्प्राणरूपं जगत्कारणं सर्वदा रक्षकं च जगत्स्वामिनं व्यापकं होकमात्रं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्नायकं विश्ववन्द्यं वरेण्यं जगत्स्वामिनं सूर्यमूर्तिं सुपूज्यं जगच्चक्षुरूपं प्रकाशम् अनन्तं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा होकचक्रं प्रभं देवदेवं प्रदीपं महातेजरूपं च शुभ्रं सदैवं प्रभुं वेदवेदान्तवेद्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। सदा सच्चिदानन्दमेकं परेशं सदा नेत्रयो विद्यमानं स्वरूपं सदा मण्डले ब्रह्मरूपं वरेण्यं स्वयं ज्योतिरूपं च सूर्यं नमामि। निजं निर्गुणं त्वत्मशादिलक्ष्यं सदा निर्मलं सत्यमानन्दमेकं सदा ध्यन्तशून्यं च तेसोऽखण्डं स्वयं ज्योतिरूपं च सूर्यं नमामि। यमरूपकं वेदविदो स्मरन्ति गच्छन्ति यन्मण्डलं तद्वतन्तः गायन्ति यमरूपकं सामवेद स्वयं ज्योतिरूपं च सूर्यं नमामि। चतुर्बाहुकं कुण्डलं रत्नयुक्तं किरीटं तथा रक्तवस्त्रं च सौम्यं सदा वालखिल्यादिभिः स्तुत्य रूपं स्वयं ज्योतिरूपं च सूर्यं नमामि। जगत्सर्जको ब्रह्मरूपस्त्वमेव जगत्पालको विष्णुरूपस्त्वमेव जगन्नाशको रुद्ररूपस्त्वमेव स्वयं ज्योतिरूपं च सूर्यं नमामि। समर्पयामि सूर्याय सूर्याष्टकमिदं स्तवं तौ दर्शनमिच्छामि प्रसन्नो भव सर्वदा। एते श्री गायत्री स्वरूप ब्रह्मचारी विरचितं श्री सूर्याष्टकं सम्पूर्णम्।